ॐ श्री नवदुर्गायै नमः। अथ महागौरी स्तोत्रम्। श्वेते वृषीशमारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यात् महादेव प्रमोददा। ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टं दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धन ऐश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरी प्रणमाम्यहं। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनी वरदा चैतन्यमयी महागौरी प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषीशमारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यात् महादेव प्रमोददा। ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टं दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धन ऐश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि
तापत्रयविनाशिनी वरदा चैतन्यमयी महागौरी प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ श्वेते वृषीशमारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टं दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम् पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धन ऐश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम् सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरी प्रणमाम्यहम् त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनी वरदा चैतन्यमयी महागौरी प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ श्वेते वृषीशमारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टं दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम् पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं
धन ऐश्वर्य प्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्य प्रदायिनीं डमरुवादनप्रियां महागौरी प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनी वरदा चैतन्यमयी महागौरी प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ श्वेते वृषीशमारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यात् महादेव प्रमोददा ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टं दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम् पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धन ऐश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरी प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनी वरदा चैतन्यमयी महागौरी प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ श्वेते वृषीशमारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यात् महादेव प्रमोददा ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टं दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्
मञ्जीरहारकेयूरा किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धन ऐश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरी प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनी वरदा चैतन्यमयी महागौरी प्रणमाम्यहम् ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ श्वेते वृषीशमारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यात् महादेव प्रमोददा ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टं दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धन ऐश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरी प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनी वरदा चैतन्यमयी महागौरी प्रणमाम्यहम् ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ श्वेते वृषीशमारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यात् महादेव प्रमोददा ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं
पूर्णेन्दुनिभां गौरीं सोमवक्त्रस्थिताम् अष्टं दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धन ऐश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरी प्रणमाम्यहं। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनी वरदा चैतन्यमयी महागौरी प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषीशमारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यात् महादेव प्रमोददा। ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्त्रस्थिताम् अष्टं दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धन ऐश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनी वरदा चैतन्यमयी महागौरी प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषीशमारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यात् महादेव प्रमोददा। ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु
महागौरीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टं दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धन ऐश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरी प्रणमाम्यहं। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनी वरदा चैतन्यमयी महागौरी प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषेशमारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यात् महादेव प्रमोददा। ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टं दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धन ऐश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरी प्रणमाम्यहं। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनी वरदा चैतन्यमयी महागौरी प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ।
श्वेते वृषीशमारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्त्रस्थिताम् अष्टं दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धन ऐश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरी प्रणमाम्यहं। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनी वरदा चैतन्यमयी महागौरी प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ। श्वेते वृषीशमारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्त्रस्थिताम् अष्टं दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धन ऐश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनी वरदा चैतन्यमयी महागौरी प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां
ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ श्वेते वृषीशमारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यात् महादेव प्रमोददा ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्त्रस्थिताम् अष्टं दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम् पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धन ऐश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरी प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनी वरदा चैतन्यमयी महागौरी प्रणमाम्यहम् ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ श्वेते वृषीशमारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यात् महादेव प्रमोददा ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्त्रस्थिताम् अष्टं दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम् पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धन ऐश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं
धनधान्यप्रदायिनी डमरुवादनप्रियां महागौरी प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनी वरदा चैतन्यमयी महागौरी प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ श्वेते वृषीशमारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यात् महादेव प्रमोददा ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टं दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम् पट्टाम्बरपरिघानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरा किङ्कणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोकमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धन ऐश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरी प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनी वरदा चैतन्यमयी महागौरी प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबको फट् पातु स्वाहा मां सर्ववदनौ